ॐ सेतुतीर्थस्थितं देवं श्रुतकल्पमहीरुहं श्रीभूनीलादिसंयुक्तं श्रीनिवासमहं भजे। Dear devotees, we are welcoming you all for today's live streaming from our Setu Tirtha Kshetram, Bridgewater Sri Venkateshwara Temple, New Jersey. Today we are starting with Sri Ushna Sahasranama Stotra Parajanam, followed by Sri Venkateshwara Swami Archana and Ananda Seva with Srinivasa Gadyam to Sri Venkateshwara Swami. So all of you keep watching and seek blessings from Sri Venkateshwara Swami, Sri Shankara Narayana Swami. Thank you and God bless you. Harihi Om. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यद्वरदवक्त्राद्याः पार्षद्याः परश्वतं विघ्नान्निघ्नन्ति सततं विश्वक्सेनन्दमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुखदादन्तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्री वैशम्पायन उवाच। श्रुत्वा धर्मानुशेषेण भावनानि च सर्वशः युधिष्ठिरस्यान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मुदाः किञ्च पन्मुच्यते जन्तर्जन्म संसारबन्धनात्। श्रीभीष्मोवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चात्यन्नित्यं भक्त्या पुरुषमं व्ययम् ध्यायं स्तुवन्नमश्चंश्च यजमानस्तमेव च अनाधिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं सुवर्णित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिगतमो मदः यद्धत्या पुण्डरीकाक्षं स्तवेरत्येन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां योग्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे तस्मैश्च प्रलयं यां देवनरेव योक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गुणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। विष्णोर्नाम सहस्रस्य वेदव्यासो महान् ऋषिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकी सुतः। अमृतांशोद्भवो बीजं शक्तिर्देवकिनन्दनाः त्रिसामाहृदयं तस्या शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तन्नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो वाणुरुतिबीजम् देवकी नन्दनसृष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः। शङ्खवर्ण कीलकम् शार्ङ्गदन्वागदाधर इत्यस्त्रम् तथाङ्गपाणिरक्षोभ्यैदनेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः सुदर्शनः कालैति दिग्बन्धः श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुकैङ्कर्यरूपे श्रीसहस्रनामजपे विनियोगः ध्यानम्। क्षीरोदन्वप्रदेशे सुजुमणिविलसत्सैकतेर्मौक्तिकानाम् मालाक्लुप्तासनस्थस्फटिकवननिभैर्मुक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैदुरभ्रैरपरिविरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुण्यादरुणगदा शङ्खवाणिर्मुकुन्दा भूपादो यस्य नाभिरवीतसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासाधिरोध्योर्मुखमपि दाहनो यस्य वास्येयमद्भिः तस्थं यस्य विश्वं दुरणरघ दुर्वदैत्यैः चित्रं रं रं यदेदं त्रिभुवनवपुषं विष्णुमेषन्नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगजयनं पद्मनाभं जुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं वेदकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गम् पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानामादिभूताय भोभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। शङ्खचक्रं जगरेणकुण्डलं गभीरवस्त्रं दरवीरुवेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं सरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरे आसीनमम्बुदश्याममायदाक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरिः ॐ। विश्वं विष्णुर्विषट्कारो भूतभव्य भवत्प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनाः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणर्भूतादिर्निधरव्ययः शम्भवो भावनो वर्ता प्रभुवः प्रभुरेश्वरः स्वयम्भो शम्भुरादित्यः पुष्कराक्षो महास्वनः अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो परप्रभोः विश्वकर्मा वनस्पष्टास्तविष्ठस्तविरो ध्रुवः ग्राह्यस्याश्वतकृष्णो प्रभूतस्त्रिकगद्धामा पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वे मेधावी विक्रमक्रमः अणुत्तमो दुराधर्ष कृतज्ञः कृतरात्मवान् सुरेशः शरणं शर्मा स्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः गजः सर्वेश्वरः सिद्धिः सिद्धिः सर्वादिरच्युतः वृषाकविरमेयात्मा सर्वयोगविनिःसृतः वसर्वसुमणाः सत्यः समात्मा संविदः समाः मोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुजरा बिभ्रर्विश्वयोनिसुचिश्रवाः अमृतस्याश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भाणुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविक्कविः लोकाध्यक्षः धर्माध्यक्षकृताकृताः चतुरात्मा चतुर्व्योहश्चतुर्दंश्वश्चतुर्भुजाः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजाः। अणघो विजयो येदा विश्वयोनिः पुनर्वसोः उपेन्द्रो वामनः प्रांशुरमोघसुजरोर्जिताः इतेन्द्रसंज्ञः सर्गः हृदात्मा नियमो यमाः वेद्यो वैद्यः सदा योगी वीराः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलाः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः महाधृधृत् महेश्वासो महीभर्त गतिः अनिरुद्धः गोविन्दो गोविदाम्बते मरे जर्दमणो हंस सुवर्णो भुजगोत्तमाः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतेः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिराः अजो दुर्मर्षणश्चास्ता दुरदात्मा दुरार्यः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषः वाचस्पतिरुधारथीः अग्रणे ग्रामणे श्रीमान् न्यायोणे दादमेरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रवाद् आवर्तनानि वृत्तात्मा संवृतः सम्भ्रमर्दनः अहः संवर्तको वह्नि अलिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वसृड् विश्वभक्विभुः सत्कर्ता सत्कृतः सादरजह्नन्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छिते सिद्धार्थ सिद्धसङ्कल्प सिद्धिद सिद्धिसाधनः वृषाहे वृषभो विष्णुर्वृषभर्वा वृषोदराः वर्धना वर्धमानस्य विविक्तसृतिसागराः दुर्धरो वाग्मे महेन्द्रो वसुदो वसोः नैकरूपावरद्रोपशिविष्टप्रकाशनाः ओजस्तेजोद्युतिधर प्रकाशात्मा प्रतापणाः वृद्धस्पष्टाक्षरो मन्द्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः शिशुबिन्दुः औषधं जगतः सेतुः सत्यधर्मपराक्रमाः भूतभव्यभवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभोः यो महाजनः अदृश्यां व्यक्तरूपश्च सहस्रजनञ्जदिते इष्टाविशिष्टशिष्टेखण्डेन हुषा क्रोधः क्रोधकर्ता विश्वबाहुर्मिहीधरः अच्युत प्रथित प्राण प्राणदो वासवानुजः अपानिधरधिष्ठानमप्रवर्त प्रतिष्ठितः स्कन्द स्कन्दधरोधरयो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यर्जनेश्वरः अनुकूलशदावृत्तः पद्मी पद्मनिभेक्षणाः पद्मनाभोरविन्दाक्ष पद्मगर्भः श्रीरभृते महर्धिरुद्धारुद्धात्मा महाशोगरुडध्वजः अतुलः शरभो भीमः समयज्ञो हरिर्हविः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वृक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवाणमिदादनाः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धि परमस्पष्टतुष्ट पुष्ट शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रदोः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः कृतः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानः प्रमाणं बीजमं व्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टोभो धर्मयोगो महामकाः नक्षत्रणेमिर्नक्षत्रे क्षमः क्षामः समेहनः यज्ञयज्ञो महेज्यश्च कृतस्तत्रम् सर्वदर्शेन वृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवरदः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरवा व्यापे नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भोदनेश्वराः धर्मकृद्धर्मकृद्धर्मे सदक्षरमक्षरम् अविज्ञाता सहस्रां सुरविधाता कृतलक्षणाः गभस्तनेमि सत्त्वस्थ सिंहाभूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः श्रीरभूतकृद्भोक्ता कपीन्द्रो भूरिदक्षिणः मृतवः सोमः पुरुजित् पुरुषोत्तमः। मुनयो जयसच्चसन्धो दाशार्हस्तात्मदाम्बरे जीवावणे साक्षी मुकुन्दोऽमित विक्रमः अम्भाणिजरणन्दात्मा महोदतिशयोऽन्तकः अजो महार्ह स्वाभाव्यो जिदामित्रप्रमोदनः आनन्दोऽनन्दनानन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्दः कनकाङ्गदी गुह्यो कबीरो गहणो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोदितकृष्णो दृढसिंहर्षणोच्युतः वरणो वारणो वृक्षपुष्कराक्षो महामणाः भगवान् भगः आनन्दी वनमाले हलायुधः आदित्यो ज्योतिरादित्य सहिष्णर्गतिसत्तमः सुधन्वा खण्डवर्षुः दारुणो द्रविणप्रदः दिविस्पृत्सर्वद्रग्व्यासो वाचस्पतिरयोर्जाः त्रिसामासामगस्साम निर्वाणं भेषजं भजग सन्न्यासकर्क्षमश्यान्तो निष्ठा शान्तिपरायणाः शुभाङ्गः शान्तिदस्रष्टा कमुदः कुवलेशयाः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियाः अणैवृत्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवाः श्रीवत्सवक्षा श्रीवास श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गसदानन्दोऽनन्द्यर्ज्योतिर्गणेश्वरः जिदात्मा विधेयात्मा सत्येऽर्तिच्छिन्न संशयः वीरणश्रवचक्षुरणीशश्चास्पदस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः युष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनाः अनिरुद्धो प्रजरधः प्रद्युम्नामित विक्रमः कालनेमिनिः वीरः शूरः शूरिर्गणेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशः हरिः कामदेवः कामबालः कामेकान्तकृतागमः अनिर्देशवपरविष्णुर्वीरानन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्म विब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः सव्यस्तव प्रियः स्तोत्रं जुदस्तोदारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीर्थकरोऽवसुरेदावसुप्रदः वसुप्रदो वासुदेवावसर्वसमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः विदुश्रेष्ठः सन्निवासस्य यामुनः भूतावासो वासुदेवः सर्वासृणयो नलः दर्पः दर्पदो दृप्तो दुर्धरो दावराजिदाः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशदारणः एकोणैकः स्वः कक्यं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्या घृतासीरजलस्कलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृते सुमेधा मेधो धन्यः सत्यमेधाधराधराः तेजो वृषोज्जिधरः सर्वशस्त्रभृताम्बराः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजाः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् वृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकजारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमाः उद्भवः सुन्दरः सुन्दरत्ननाभः अर्को वाचजनशृङ्गे जयन्तः सर्वविजये स्वर्णबिन्दरक्षोभ्यः सर्वभागेश्वरेश्वरः महाहृदो महाकृतो महाभूतो महानिधिः यः पावनो नलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः क्षुद्रजिच्छुद्रदावनाः निग्रोधो अश्वत्थश्चानूरान्ध्रनिषोदनः सहस्रार्चिः सप्तजह्वः सप्तैधा सप्तवाहनः अमोर्तरणखो जिञ्जो भयकृद्भयनादनाः अणर्बृहत्कृजस्थूलो गणभननिगृणो महान् धृतश्वधृतस्वास्थ्य प्राग्वंश वंशवर्धनः भारवुत्कथितो योगी योगी सर्वकामदाः आश्रवश्रवणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमेदादमाः पराजितः सर्वतः नियन्दा नियमो यमाः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणाः अभिप्राय प्रियारोरः प्रियकृत् प्रीतिवर्धनाः सगतिर्ज्योतिस्रुचुर्हुतभग्विभोः कविर्विलोचनः सूर्यः सवितारविलोचनाः अनन्तौदवद्भोक्ता सुखदो नैकदोऽग्रजाः अनिर्भिन्नः सदा मर्षि लोकाधिष्ठानमद्भुताः सनात् सनातनतपः कविरः कविलव्ययः स्वस्तिदः स्वस्तिकरः स्वस्ति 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 दक्षिणाः रौद्रः कुण्डले चक्रे विक्रम्योर्जितजातनाः शब्दादिकः शब्दसः शशरः सर्वरैकराः अक्रोरः पेशलो दक्षो दक्षिणः क्षमिणाम्बराः विद्वत्तमो वीरभयः पुण्यश्रवणकीर्तनाः उत्तारणो दुष्कृतेः पुण्यो दुःस्वप्ननाजनाः वीराः रक्षणः जीवनं प्रियवस्थिताः अनन्तरोपानन्दश्रीर्जितमन्यर्भयापहः चतुरश्लोकभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भोर्भुवो लक्ष्मी सुवीरोर्जराङ्गदाः जननो जनजन्मादर्भीमा भीमपराक्रमः आधारणयो धाता पुष्पः सप्रजागराः ऊर्ध्वगः प्रमाणं प्राणनिलयः प्राणभुत् प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरादिगाः भोर्भवः स्वस्तरस्तारः सविदा प्रविदा यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनाः यज्ञभृद्यज्ञगुरुद्यज्ञे यज्ञभोग्यज्ञसाधनाः यज्ञान्तर्गद्यज्ञोह्यवन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानस्सावगायनाः देवकीनन्दनः सृष्टाक्षदीशः पापनाशनाः शङ्खवृन्दके चक्रे शार्ङ्गदन्वागदाधराः तथाङ्गवाणि रक्षोभ्य सर्वप्रारणायुधाः श्री सर्वप्रारणायुध ओं नम इति प्रणमाले गते शार्ङ्गे शङ्खे चक्रे च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतो प्रणमाले गते शार्ङ्गे शङ्खे चक्रे च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतो प्रणमाले गते शार्ङ्गे शङ्खे चक्रे च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतो वासुदेवोऽभिरक्षत ओं नम इति सङ्कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् यैदं शृणुयान् नित्यं यश्चापि पुनकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमत्रे च मानवाः वेदान्तगो ब्राह्मणश्च क्षत्रिय वैश्योधनसमृद्धस्य शूद्रः सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्ममर्धार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामे प्रजार्थे चाप्नुयात् प्रजाः गतिमान्यसदोत्थाय सृजस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेत प्रकीर्तयेत् दश प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेय प्राप्नोत्युनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्योगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात् भयान्मुच्येत वीतस्थो मुच्येतामन्न आपदः दुर्गान्यति तरत्याशु पुरुष पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यं भक्तसमन्विताः वासुदेवाश्रयो मृत्यो वासुदेव ब्रह्मजनादनम् वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि वैर्नैवोपजायते इमं स्तवमदीयाण श्रद्धा भक्तिसमन्विताः विद्येदात्मसुखक्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न जमात्सरियन्न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे ज्योत्सचन्द्रार्कनक्षत्रं खन्दिजो भूर्महोदधि वसुदेवस्य वीर्येण धृतानि महात्मनः सुरासुरगन्धर्वं देक्षोरगराक्षसं जगत्पदे वर्तते कृष्णस्य इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहो क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमं परिकल्पिताः आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः विजयः पितरो देवा महाभूतानि दातवाः जङ्गमा जङ्गमञ्जेतं जगन्नारायणोद्भवम्। योगो ज्ञानं ददाजाङ्घ्यं विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानं एतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं तदद्भूतान्यनेहदा त्रीन् व्याप्य भूतात्मा भुङ्क्ते विश्वभगव्यया। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेजेच्छेत् पुरुषश्रेय प्राप्तं गानि च। विश्वेश्वरमजं देवं जगतः प्रभुं व्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवों नम इति। अर्जुन उवाच पद्मपत्रविशालाक्षा पद्मनाभगुरोत्तमा भक्तानामनुरक्तानां त्राता भवजनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तुतिमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ओं नम इति। व्यास उवाच वासनाद् वासुदेवस्य वासुदं ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु तव ओं नम इति। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठिते पण्डिते नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन ओं नम इति। ब्रह्मोवाच नमोऽस्तनन्दाय सहस्रमूर्तये सहस्रपादाक्षिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। श्रीसहस्रकोटियुगधारिण ओं नम इति। सञ्जय उवाच यत्र योगीश्वर कृष्णो धनुर्धरः तत्र श्रीर्विजयोर्भवति ध्रुवाणि धर्मधर्ममा। श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषण्णाः सजलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ते पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदाम् हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टबलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजसिंहपद्मनिधिभिर्युक्तां तदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलधरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिगिरिप्रसीदमख्यम् प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम्। वाचं पद्मालयां पद्मां स्वाहां सुधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं तदसञ्चितं दीप्तां वसुधां वसुधारिणीम् नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां वृद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम् पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम् नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहामि शस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेण सौम्यां शुभप्रदां नृपमेष्वगदानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं। नवदुर्गां महाकालीं ब्रह्म विष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नान् नमामि भुवनेश्वरीम्। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीम् दासीभूतसमस्तदेववनिदां लोकैकदीपाङ्कुराम् श्रीमन्मन्दगणाक्षलब्धविभवद्ब्रह्मेन्द्र गङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। मातर्नमामि कमले कमलायदाक्षि श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततन्नमदां शरण्ये। सर्वमङ्गल माङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं, लोकाः समस्ताः सुखिनो भवन्तु। सर्वं श्रीकृष्णार्पणमस्तु। ओमस्मद्गुरुभ्यो नमः। कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। विरक्ताय स्वामि पुष्करणीतटे रमयारममाणाय वेङ्कटेशाय मङ्गलम्। मङ्गलाशासनपरेर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः సత్కృదాయాస్తు మంగళం. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. ఓం హే దేవదేవోత్తమ దేవతా సార్వభౌమ శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయక వేద వేదాంత వేద్య పురాణ పురుషోత్తమ శ్రీ పద్మావతి గోదా సమేత శ్రీ వెంకటేశ్వర స్వామినః కృపయా సాయం తిరువారాధన సమయే వేద ఇతిహాస పురాణ స్తోత్ర దివ్య ప్రబంధాదీనవధారయ తేషు ప్రథమతః ఋగ్వేద ప్రియా ఋగ్వేదమవధారయ. ఓం అగ్నిమీళే పురోహితం యజ్ఞస్య దేవమృత్విజం హోతారం రత్నధాతామం. ఓం స్వస్తి. యజుర్వేద ప్రియా యజుర్వేదమవధారయ. ఇషేత్పోర్జేత్వా వాయవస్థ దేవోవస్సవితా ప్రార్పాయతు శ్రేష్ఠాదమాయ కర్మాణి ఆప్యాయధ్వమఘ్న్యా ఇంద్రాయ భాగం ప్రజావాతీర్ణమేవ ఆయక్ష్మాః మావస్తేన ఏషతమాఘసగ్నోసః ధ్రువా అస్మిన్ గోపాతౌ స్యాత బహ్వీः యజమానస్య పశూన్ పాహి వసోః పవిత్రామసి. ఓం స్వస్తి. సామవేద ప్రియా సామవేదమవధారయ. అగ్న ఆయాహి వీతయే గృణానో హవ్యదాతయే జ్ఞోతా సత్సి బర్హిషి. ఓం స్వస్తి. అథర్వవేద ప్రియా అథర్వవేదమవధారయ. ఓం షన్నో దేవీరభిష్టాయ ఆపో భవంతి పీతయే శయ్యోరభిస్రావంతు నః. ఓం స్వస్తి. ఉపనిషత్పాఠ ప్రియా ఉపనిషత్పాఠమవధారయ. ఓమిత్యగ్రే వ్యాహరేతు నమ ఇతి పశ్చాత్ నారాయణాయేత్యుపరిష్టాత్ ఓమిత్యేకాక్షరం నమ ఇతి ద్వే అక్షరే నారాయణాయేతి పంచాక్షరాణి ఏతద్వై నారాయణస్యాష్టాక్షరం పదం यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रुवः सर्वमायुरेति विन्दते प्राजापत्यं राजस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति य एवं वेद इत्युपनिषत्। ॐ स्वस्ति। अथ गृह्यसूत्रमवधारय। अथ कर्माण्याचाराद्यानि गृह्यन्तोदकैन पूर्वपक्षाः पुण्यायेषु कार्याणि यज्ञोपवीतिना प्रदक्षिणम्। अथ कल्पसूत्रमवधारय। अथातः सामयाचारिकान् धर्मान् व्याख्यास्यामः। धर्मज्ञः समयः प्रमाणं वेदाश्च चत्वारो वर्णाः ब्राह्मणक्षत्रियवैश्यशूद्राः तेषां पूर्वतः पूर्वो जन्मतः श्रेयान्। ॐ स्वस्ति। अथ क्षेत्रमाहात्म्यप्रिया क्षेत्रमाहात्म्यमवधारय। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। सेतुतीर्थस्थितं देवं। कृतकल्पमहीरुहम् श्रीभूनीलादिसंयुक्तम् श्रीनिवासमहं भजे। ॐ स्वस्ति। श्रीविष्णुसहस्रनामस्तोत्रप्रियाम् श्रीविष्णुसहस्रनामस्तोत्रम् वनमालीगदेशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमालीगदेशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। ॐ स्वस्ति। पितरादिविंशतिमवधारय श्रीमाधवाङ्घ्रिजलजद्वय नित्यसेवा प्रेमाविलासय पराङ्कुशपादभक्तम् कामादिदोषहरमात्मपदाश्रितानाम् रामानुजम् यतिपतिम् प्रणमामि मूर्ध्ना। ॐ स्वस्ति। ॐ एतेषाम् आगतानाम् भक्तानाम् क्षेमस्थैर्यधैर्यवीर्य विजयाभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् श्री श्रीनिवासस्वामिनः दिव्यानुग्रह कृपाकटाक्षसिद्ध्यर्थम् अष्टोत्तर शतनामार्चन पूजाम् करिष्ये। ॐ श्रीवेङ्कटाचलाधीशम् श्रियाध्यासितवक्षसम् श्रितचेतनमन्दारम् श्रीनिवासमहं भजे। ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ वासुदेवाय नमः। ॐ सङ्कर्षणाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ अधोक्षदाय नमः। ॐ नारसिंहाय नमः। ॐ अच्युताय नमः। ॐ जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीवेङ्कटेशाय नमः। ॐ शेषाद्रिनिलयाय नमः। ॐ वृषदुर्गोचराय नमः। ॐ विष्णवे नमः। ॐ सदञ्जनगिरीशाय नमः। ॐ वृषाद्रिपतये नमः। ॐ मेरुपुत्रगिरीशाय नमः। ॐ सरस्वामी तटीजुषे नमः। ॐ कुमारागल्पसेव्याय नमः। ॐ वज्रदृग्विषयाय नमः। ॐ सुवर्चलासुदन्यस्तसैनापत्यपराय नमः। ॐ रामाय नमः। ॐ पद्मनाभाय नमः। ॐ सदावाजस्तुताय नमः। ॐ त्यक्तवैकुण्ठलोकाय नमः। ॐ गिरिकुञ्जविहारिणे नमः। ॐ हरिचन्दनगोत्रेन्द्रस्वामिने नमः। ॐ शङ्खराजन्यनेत्राब्जविषयाय नमः। ॐ वसूपरिचरत्रात्रे नमः। ॐ कृष्णाय नमः। ॐ अब्धिकन्यापरिष्वक्तवक्षसे नमः। ॐ वेङ्कटाय नमः। ॐ सनकादिमहायोगिपूजिताय नमः। ॐ देवजित्प्रमुखानन्तदैत्यसङ्घप्रणाशिने नमः। ॐ श्वेतद्वीपवसन्मुक्तपूजिताङ्घ्रियुगाय नमः। ॐ शेषपर्वतरूपत्वप्रकाशनपराय नमः। ॐ सानुस्थापिततार्क्ष्याय नमः। ॐ तार्क्ष्यासरनिवासने नमः। ॐ मायागूढविमानाय नमः। ॐ गरुडस्कन्धवासिने नमः। ॐ अनन्तशरसे नमः। ॐ अनन्ताक्षाय नमः। ॐ अनन्तचरणाय नमः। ॐ श्रीशैलनिलयाय नमः। ॐ दामोदराय नमः। ॐ नीलमेघनिभाय नमः। ॐ ब्रह्मादिदेवदुर्दर्श विश्वरूपाय नमः। ॐ वैकुण्ठागतसद्येम विमानान्तर्गताय नमः। ॐ अगस्त्याभ्यर्थिताशेषजनदुर्गोचराय नमः। ॐ वासुदेवाय नमः। ॐ हरये नमः। ॐ तीर्थपञ्चकवासिने नमः। ॐ वामदेवप्रियाय नमः। ॐ जनकेष्टप्रदाय नमः। ॐ मार्कण्डेय महातीर्थजातपुण्यप्रदाय नमः। ॐ वाक्पतिब्रह्मदात्रे नमः। ॐ चन्द्रलावण्यदायिने नमः। ॐ नारायणनगेशाय नमः। ॐ ब्रह्मगुप्तोत्सवाय नमः। ॐ शङ्खचक्रवरानम्रलसत्करतलाय नमः। ॐ द्रवन्मृगमदाशक्तविग्रहाय नमः। ॐ केशवाय नमः। ॐ नित्ययौवनमूर्तये नमः। ॐ अर्धितार्थप्रदात्रे नमः। ॐ विश्वतीर्थागहारिणे नमः। ॐ तीर्थस्वामि सरस्नाथ जनाभीष्टप्रदाय नमः। ॐ कुमारधारिकावासस्कन्दाभीष्टप्रदाय नमः। ॐ जानुदग्ध्मसमुद्भूतगोत्रिणे नमः। ॐ कूर्ममूर्तये नमः। ॐ किन्नरद्वन्द्वशापान्तप्रदात्रे नमः। ॐ विभवे नमः। ॐ वैखानसमुनिश्रेष्ठपूजिताय नमः। ॐ सिंहाचरणनिवासाय नमः। ॐ श्रीमन्नारायणाय नमः। ॐ सद्भक्तनीलकण्ठ्यार्च नृसिंहाय नमः। ॐ कुमुदाक्षगणश्रेष्ठसैनापत्यप्रदाय नमः। ॐ दुर्मेधप्राणहर्त्रे नमः। ॐ श्रीधराय नमः। ॐ क्षत्रियान्तकरामाय नमः। ॐ मत्स्यरूपाय नमः। ॐ पाण्डवारिप्रहर्त्रे नमः। ॐ श्रीकराय नमः। ॐ उपद्यकाप्रदेशस्थशङ्करध्यातमूर्तये नमः। ॐ रुक्माब्जसरसेकूललक्ष्मीकृततपस्विने नमः। ॐ लसल्लक्ष्मीकराम्भोजदत्तकल्हारकस्त्रिये नमः। ॐ सालग्रामनिवासाय नमः। ॐ शुकदुर्गोचराय नमः। ॐ नारायणार्थिदाशेषजनदृग्विषयाय नमः। ॐ मृगयारसिकाय नमः। ॐ वृषभासुरहारिणे नमः। ॐ अञ्जनागोत्रपतये नमः। ॐ वृषभाचलवासिने नमः। ॐ अञ्जनासुतदात्रे नमः। ॐ माधवीयाघहारिणे नमः। ॐ प्रियङ्गुप्रियभक्षाय नमः। ॐ श्वेतकोलवराय नमः। ॐ नीलधेनुपयोधारा ఏకదేహోద్భవాయ నమః। ఓం శంకరప్రియమిత్రాయ నమః। ఓం చోళపుత్రప్రియాయ నమః। ఓం సుధర్మణే సుచైతన్యప్రదాత్రే నమః। ఓం మధుఘాతినే నమః। ఓం కృష్ణాఖ్య విప్రవేదాంతదేశికత్వప్రదాయ నమః। ఓం వరాహాచరణాథాయ నమః। ఓం బలభద్రాయ నమః। ఓం త్రివిక్రమాయ నమః। ఓం మహతే నమః। ఓం ఋషికేశాయ నమః। ఓం అచ్యుతాయ నమః। ఓం నీలాద్రినిలయాయ నమః। ఓం క్షీరాబ్దినాథాయ నమః। ఓం వైకుంఠాచలవాసినే నమః। ఓం ముకుందాయ నమః। ఓం నిత్యాయ నమః। ఓం అనంతాయ నమః। ఓం విరించాభ్యర్థితానేక సౌమ్యరూపాయ నమః। ఓం సువర్ణముఖరే స్నాత మనుజాభీష్టదాయినే నమః। ఓం హరాయుధ జగత్తీర్థ సమస్తఫలదాయినే నమః। ఓం గోవిందాయ నమః। ఓం సమస్త పరివారాయ సర్వదివ్య మంగళ విగ్రహాయ శ్రీమతీ నారాయణాయ నమః। నానావిధ పరిమళ పత్ర పుష్పాణి సమర్పయామి, నైవేద్యం సమర్పయామి। ఓం దేవస్య పూష్ణోహస్తాభ్యాం ఆదదే ఆనందమంగళ నిరాజన దీపం సందర్శయామి। లక్ష్మీకరలాక్షాంగసాక్ష శ్రీవత్సవక్షసే శ్రీమంతరాయ సర్వేషాం శ్రీరంగేశాయ మంగళం। శ్రీలక్ష్మాంతాయ కళ్యాణ నిధయే నిధయేర్ధినాం శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం। అస్య శ్రీస్తనకస్తూరి వాసనాభాసితోరసే శ్రీహస్తిగిరినాథాయ దేవరాజాయ మంగళం। కమలాభుజకస్తూరి కర్దమాంకితవక్షసే సాధవాద్రినివాసాయ సంపత్మిత్రాయ మంగళం। నీలాచలనివాసాయ నిత్యాయ పరమాత్మనే సుభద్రాం ప్రాణనాథాయ జగన్నాథాయ మంగళం। ఓర్తిష్టమాలికాబంధగంధబంధురతిష్ణవే విష్ణుతనోజాయై గోదాయై నిత్యమంగళం। శ్రీనగర్యాం మహాప్రియాం తామ్రపన్నుత్తరేతనే భవగోపాయ మంగళం। కేశోవాన్ సైన్యనాథోవాన్ సాత్వికైః సుతర్క్యాయ మహాప్రాజ్ఞైర్భాష్యకారాయ మంగళం। తులామూలావతీర్ణాయ దోషితాఖిల సూరయే సౌమ్యదామాతృమునయే శేషాం సాయాస్తు మంగళం। మదాచార్య పురోగమైః సర్వైశ్చ పూర్వైరాచార్యైః సత్కృతాయాస్తు మంగళం। ఓం తద్విష్ణోః పరమం పదగం సదా పశ్యంతి సూరయः దివేవ చక్షురాతతం తద్విప్రాసో విభన్యవో జాగృవాం హస్తమింధతే విష్ణోర్యత్పారమం పదం పర్యాప్త్యానంతరాయాయ సర్వస్తోమోతిరాత్ర ఉత్తమమహర్భవతి సర్వస్యాప్యై సర్వస్యజిత్యై సర్వమేవ తేనాప్నోతి సర్వం జయతి। నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణుః ప్రచోదయాత్। మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీః ప్రచోదయాత్। నిరంజనాయ విద్మహే నిరాభాసాయ ధీమహి తన్న శ్రీనివాసః ప్రచోదయాత్। దేవస్య దేవ్యోః అనంత అనంత భోగో అస్తు। స్వస్తి మంత్రార్థాః సత్యాः సబలాः సంచిత్ భవంతో మహాంతో అనుగృహ్ణంతు। అస్మిన్ దేశే స్థితానాం బ్రాహ్మణాదీనాం చాతుర్వర్ణానాం చ వ్యాధిశోరదుర్భిక్ష। अनाविष्टराजबाधादि सर्वोपद्रवशान्तिरस्तु। देशोऽयं निरपद्रवोऽस्तु। राजा धार्मिको विजयोऽस्तु। समस्त सन्मङ्गलानि सन्तु। सर्वे जनाः सुखिनो भवन्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। சதித்தருளாகலகில்லேன் அலர்மேல் மங்கையொரு நிகரில் புகழாயுலகமுன்னுடையாய் என்னையாழ்வானே நிகரிலமரர் முனிக்கணங்கள் விரும்பும் திருவேங்கடத்தானே புகழன்னில்லாடியேன் உன்னடி கீழ மறந்து புகுந்தேனே அகலகில்லேன் நிறையமென்னோ அலர்மேல் மங்கையுற மார்பான் நிகரில் புகழாயுலகமுன்னுடையாய் என்னையாழ்வானே நிகரிலமரர் முனிக்கணங்கள் விரும்பும் திருவேங்கடத்தானே புகழன்னில்லாடியேன் உன்னடி கீழமறந்து புகுந்தேனே அடிக்கீழமறந்து புகுந்து அடீர் வான்மினன் நன்னருள் கொடுக்கும் படிக்கீரெல்லா பெருமானை பயணக் குருகூர் சடகோபான் முடிப்பான் சொன்னாயிரத்து திருவேங்கடத்து சிவபத்தும் பிடித்தார் பிடித்தார் வீற்றிருந்து பெரியவான் நிலாவுவரே அடிக்கீழமறந்து புகுந்து அடீர் வான்மினன் நன்னருள் கொடுக்கும் படிக்கீரெல்லா பெருமானை பயணக் குருகூர் சடகோபன் முடிப்பான் சொன்ன ஆயிரத்து திருவேங்கடத்து சிவபத்தும் பிடித்தார் பிடித்தார் வீற்றிருந்து பெரியவானுள் நிலாவுவரே. பல்லாண்டு பல்லாண்டு பல்லாயிரத்தாண்டு பல கோடி நூறாயிரம் மல்லாண்டு தந்தோள் மணிவண்ணான் இன்செய்வட செவ்வி திருக்காப்பு அடியோமோடன் நின்றோடும் திருவின்னியாயிரம் பல்லாண்டு வடிவாயனன் வளமார்பினல் வாடுகின்ற மங்கையும் பல்லாண்டு வடிவார சோதி வளத்துறையும் சுரராழியும் பல்லாண்டு படைபோர் புக்கு முடங்கும் அப்பாஞ்ச சந்நியமும் பல்லாண்டீடு கொண்டலவாடா வெங்கடரமணா கோவிந்தா సేతుతీర్థ నివాస శ్రీనివాస గోవింద. సర్వదేశ దశాకాలే స్వవ్యాహత పరాక్రమ రామానుజార్య దివ్యాజ్ఞ వర్ధతామభివర్ధతాం రామానుజార్య దివ్యాజ్ఞ ప్రతివాసరముజ్వల దిగంధ వ్యాపిని భూయాత్ సాహిలోకహితైషిణి శ్రీమన్న శ్రీరంగ శ్రియమనుపద్రవ అనుదినం సంవర్ధయ శ్రీమన్ శ్రీరంగ శ్రియమనుపద్రవ అనుదినం సంవర్ధయ. నమ శ్రీశైలనాథాయ కుందేనగరజన్మనే ప్రసాదలబ్ధ పరమప్రాప్య కైంకర్యశాలినే శ్రీశైలేశదయా పాత్రం శ్రీభక్త్యాదిగుణార్ణవం యతీంద్ర ప్రవణం వందే రమ్యజా మాతరం మునిం. வாடி திருவாயிமுடைப்பிள்ளை மாதகவாழ் வாழும் மணவாள மாமுனிவன் வாழியவன் மாறன் திருவாய் முடுப்பொருளை மாநிலத்தோர் தேரும் வடிவுரைக்கும் சீர் செய்யதாமரைத்தாலினை வாழியே சேலே வாழ் திருநாபி வாழியே சுயமார்பம் புருணோலும் வாழியே சுந்தர திருத்தோலினை வாழியே கஜிமேந்திய முக்கோலும் வாழியே கருணை பொங்கிய கண்ணினை வாழியே பொயிலாத மணவாள மாமுனி குந்தி வாழ்வுகள் வாழ் வாழியே அடியார்கள் வாழ அரங்கநகர் வாழ சடகோபன் தந்த மின்னோள் வாழ கடல் சூழ்ந்த மண்ணுலகும் வாழ மணவாள மாமுனியே. जनमूर्ध विभूषणं यत् सम्पच्च सात्विकजनस्य यदेव नित्यं यद्वा शरण्यमशरण्यजनस्य पुण्यं तत्संश्रये मवकुलाभरणाङ्घ्रियुग्मं भक्तिप्रभाव भवदद्भुत भावबन्ध बन्धु प्रणयसाररसौघपूर्णः वेदार्थरत्ननिधिरच्युत दिव्यधाम जियात्पराङ्कुशभयोधिरसीम भूम विषं जुषामहे कृष्णतृष्णातत्त्वमिवोदितं सहस्रशाखां यो द्राक्षी द्राविडीं ब्रह्म संहितां यद्गो सहस्रमपहन्ति तमांसि पुंसां नारायणो वसति यत्र स शङ्खचक्रः यन्मण्डलं श्रुतिगतं प्रणमन्ति विप्राः तस्मै नमो वकुलभूषण भास्कराय पत्युश्रियः प्रसादेन प्राप्त सार्वज्ञ सम्पदं प्रपन्नजनकूटस्थं प्रपद्ये श्रीपराङ्कुशं षठगोपमुनिं वन्दे शठानां बुद्धिदूषणम् अज्ञानां ज्ञानतिलकं। मूलसंश्रयम् वन्दे जगदाभरणं मुनिं यश्रुतेरुत्तरं भागं चक्रे द्राविडभाषय बहुलालं कृतं श्रीमत् षडगोपपदद्वयम् अस्मत्कुलधनं भोग्यम् अस्तु मे मूर्ध्निभूषणम् नमज्जनस्य चित्तभित्तिभक्तिचित्रतूलिकः भवाहि वीर्यभञ्जने नरेन्द्रमन्त्रयन्त्रणा प्रपन्नलोककैरवप्रसन्नचारुचन्द्रिका शठारिहस्तमुद्रिका हठात् करोतु मे तमः। श्रीवेङ्कटाद्रिनिलयः कमला कामुकः पुमान् अभङ्गुरविभूतिर्नः। तरङ्गयतु मङ्गलम्। श्रीमदखिलमहीमण्डलमण्डनधरणीधरमण्डलाखण्डलस्य निखिलसुरासुरवन्दितवराह क्षेत्रविभूषणस्य शेषाचल गरुडाचल वृषभाचल नारायणाचलाञ्जनाचलादिशिखरिमालाकुलस्य नाथमुखबोधनिधि विधिगुणसाभरण तत्त्वनिधि भक्तिगुणपूर्ण श्रीशैलपूर्ण गुणवशवदं परमपुरुष कृपापूर विभ्रमतुङ्ग शृङ्ग गलद्गगन गङ्गा समालिङ्गितस्य श्रीमातिगगुण रामानुजमुनि नामाङ्कित बहुभूमाश्रय सुरधामालयवन रामायतवन सीमा परिवृत विशङ्कटधर निरन्तर विजृम्भित भक्तिरस निर्झरानन्तार्याहार्य प्रस्रवण धारापूर विभ्रमद सलिल भर भरित महातटाक मण्डितस्य कलिकर्दम मलमर्दम कलितोद्यम विलसद्यम नियमादिम मुनिगण निषेव्यमान प्रत्यक्षे भवन् निज सलिल समज्जन नमज्जन निखिल पापनाशन पापनाशन तीर्थाध्यासितस्य मुरारि सेवक जरादि पीडित निरार्ति जीवन निरास भूसुर वराति सुन्दर सुराङ्गनारति कराङ्ग सौष्ठव कुमारताकृति कुमार तारक समापनोदय तनून पातक महापदामय विहापनोदित सकल भुवन विदित कुमार धाराभिधान तीर्थाधिष्ठितस्य धरणितल गत सकल हत कलिल शुभ सलिल गत बहुल विविध मल हति चतुर रुचिरतर विलोकन मात्र विदलित विविध महापादक स्वामी पुष्करिणी समेतस्य बहुसंकट नरकावट पततुत्कट कलिकङ्कट कलिशोद्भट जनपातक विनिपातक रुचिनाटक करहाटक कलशाहृत कमलारत शुभमज्जन जलसज्जन भरित निज दुरित हति निरत जन सतत निरर्गल पेपीयमान सलिल संभृत विशङ्कट कटाह तीर्थ विभूषितस्य एवमादिम भूरि मञ्जिम सर्वपातक गर्वहापक सिन्धुडम्बर हारि सम्बर विविध विपुल पुण्यतीर्थ निवह निवासस्य श्री वेङ्कटाचलस्य शिखर शेखर महाकल्पशाखी खर्वे भवतद गर्वे कृत गुरु मेर्वे सगुरु मुखोर्वे धर कुलतोर्वे करैततोर्वे धर शिखरोर्वे सतत सदूर्वे कृति चरण नवघन सर्व चर्वण निपुण तनु किरण मसुर्णित गिरिशिखर शेखर तरुणिकर तिमिरः वाणीपति सर्वाणि दैतीन्द्राणीश्वर मुखवाणी योरसवेणी नुभशुभवाणी नुत महिमाणी यस्तर कोणी भवदखिल भुवन भवनोदरः वैमानिक गुरु भूमाधिक गुण रामानुज कृत धामा कर कर धामारिदर लालामस्त कनक धामायित निज रामालय नव किसलमय तोरण मालायित वनमालाधरः कालाम्बुदमालानिभ नीलालक जलावृत बालाब्ज सलीलामल पालाङ्क समूलामृत धाराद्वयावधीरन धीर ललित विशतर घन घन सारमयोर्ध्वपुण्ड्र रेखाद्वयर्शिरः सुविकस्वर दडभास्वर कमलोदर गतमेदुर नवकेसुर ततिभासुर परिपिञ्जर कनकाम्बर कदलितादल दलितोदर तदालम्भ जम्भरिपुमणिस्तम्भ गम्भीरि मदस्तम्भ समुज्जृम्भमान पीवरोरयुगल तदालम्ब पृथुर कदली मुकुल मदहरण जङ्घाल जङ्घायुगलः नव्यदल भव्यमल पीतमल शोणिमल सन्मृदुल सत्किसलयाश्रुजल काळिबन शोलतनक्पद कमल निजाश्रय बल भङ्गीकृत शरदिन्दुमण्डले विभ्रमदादभ्र शुभ्र पुनर्भुवनाधिष्ठिताङ्गुलीगाढ निपीडित पद्मासनः जानुतलावधि लम्बि विडम्बित वारण शुण्डादम्ब विजृम्भित नीलमणिमयक मणिमय कल्पक शाखा विभ्रमदाये मृणाललतायत समुज्ज्वलतर कनकवलय वेल्लीतैकतर बाहुदण्डयुगलः युगपदुदित कोटि खरकर हिमकर मण्डल जाज्वल्यमान सुदर्शन पाञ्चजन्य समुत्तुङ्गित शृङ्गापर बाहुयुगलः अभिनवशान समुत्तेजित महामहा नीलखण्ड मदखण्डन नवि निपुण नवीन परितप्त कार्तस्वर कवचित महनीय पृथल सालग्राम परम्परा गुम्फित नाभिमण्डल पर्यन्त लम्बमान प्रालम्ब दीप्ति समालम्बित विशाल वक्षस्थलः गङ्गाधुर तुङ्गाकृति भङ्गावलि भाङ्गावह सौधावलि बाधावह धारा निभहारावलि दूराहत गेहान्तर मोहावह। महिममसुर्णित महातिमिरः पिङ्गाकृतिर्भृङ्गारुणि भाङ्गारदलाङ्गामल निष्कासित दुष्कार्यघ निष्कावल दीप प्रभणीपत्सवितापप्रद कनकमालिकाभिशङ्कित सर्वाङ्गः नवदलित मृदुललित कमल तति महद मदभीति चतुरतर पृथुलतर सरसरत कनकमय रसमर श्रीकण्ठिका कमनीय कण्ठः वातासनाधिपति शयन काम परिचरण कृतेत रति समेताखिल वनधर तति मदकर कनकमय नागाभरण परिवीताखिलाङ्ग वगमित शयन भूताहिराज जातातिशयः रविकोटि परिपाटी धरकोटि रवराटी कितवाटी रसधाटी धरमणि कनकन विरण विसृणितातिमिर मोह गर्भगेहः अपरमित विविध भुवन भरिताखण्ड ब्रह्माण्ड मण्डल पिचण्डिलः आर्यधुर्यानन्तार्य पवित्र खनित्र पात पात्रीकृत निज चुबुक गत व्रण किन विभूषण वहन सूचित श्रुतजन वत्सलतातिशयः मड्डुडिण्डिमढमरुजच्छरि काहली पटहावली मृदुमर्दलादि मृदङ्ग दुन्दुभि ढक्किकामुक हृद्यवाद्यक मधुर मङ्गल नादमेदुर नाट नारभे भूपाल बिलहरि मायामाळव गौळ असावेरी सावेरी शुद्ध सावेरी देवगान्धारी धन्यासी बेगड हिंदुस्तानी कापी तोडी नाटक रंगे श्रीराग सहन अठार सारंगे दर्पार पंतु वराळे वराळे कल्याणी भूरि कल्याणी यमुना कल्याणी कुशेणी जंजोठे कौमारी कन्नड करहर प्रिया कलहंसनाद नामक्रिया मुखारितोडी पुन्नागवराळी काम्भोज भैरवी विदकुल काम्भोजी आनंद भैरवी शंकराभरण मोहन हे गुप्ती सौराष्ट्रे नीलांबरे गुणक्रिया मेघगर्जनी हंसध्वनि शोकवराळी मध्यमावती जुञ्जुरुटी सुरुटी द्विजावन्ती मलयांबरी कापी परशुधरासरी देशिकतोडी आहीर वसंत गौली पंच केदार गौळ कनकांगी रत्नांगी गानमूर्ती वनस्पती वाचस्पती दानवती मानरूपी सेनापती हनुमत्तोडी धेनुका नाटक प्रिया कोकिल प्रिया रूपवती गायक प्रिया वकुलभरण चक्रवाक सूर्यकांत हाटकांबरी झुंकार ध्वनि नटभैरवी गीर्वाणी हरिकाम्भोधि धीर शंकराभरण नागानंदिनी यागप्रिया विसृमर सरसगान रसरुचिर संतत संतन्यमान नित्योत्सव भक्षोत्सव मासोत्सव संवत्सरोत्सवादि विविधोत्सव कृतानन्दः श्रीमदानंद निलय विमानवासः सतत पद्मालया पदपद्मरेणु संचित विशाल वक्षस्थल पटवासः श्री श्रीनिवासः सुप्रसन्नो विजयता श्रीमदलर्मेल मंगा समेत श्री श्रीनिवास स्वामी सुप्रीत सुप्रसन्नो वरदो भूत्वा पनस पाटले पालास बिल्व पुन्नाग चूत कदली चंदन चंपक मंजुल मंदार हिंजुलादि तिलक मातुलुंग नारिकेल क्रौंचाशोक माधूकामरक हिंदुक नागकेतन पूर्णगंध पूर्णगंध रसगंध वन मंजुल खर्जूरसाल कोवितार हिंताళ పనస వికట వైకస వరుణ తరుఘర మరణ విచులుంకాశ్వత్థ యక్ష వసుధ వర్మాధ మంత్రిణి సింత్రిణే బోధ న్యగ్రోధ ఘటపటల జంబూమతల్లి వసతి వాసతి జీవనే పోషణే ప్రముఖ నిఖిల సందోహ తమాల మాల మహిత విరాజమాన శశక మయూర హంస భారద్వాజ కోకిల చక్రవాక కపోత గరుడ నానా నారాయణ నానావిధ పక్షిజాత సమూహ బ్రహ్మక్షత్రియ వైశ్య శూద్ర నానాజాత్యుద్భవ దేవతా నిర్మాణ మాణిక్య వజ్ర వైఢూర్య గోమేధిక పుష్యరాగ పద్మరాగేంద్ర ప్రవాళ మౌక్తిక స్ఫటిక హేమరత్న ఖచిత జగద్ధగాయమాన రథ గజ తురగ పదాతి సేవా సమూహ భేరీ మర్దల మురవక ఝుల్లరి శంఖ కాహల నృత్య గీత తాళ వాద్య కుంభవాద్య పంచముఖ వాద్య అహమీ మార్గం నటీ వాద్య చిటికుంతల వాద్య సురటి చోండో వాద్య తిమిర కవితాళ వాద్య చక్కరాగ్రవాద్య ఘంటాతాడన బ్రహ్మతాళ సమతాళ కోట్టరీతాళ చక్కరీతాళ ఎక్కాళ ధారావాద్య పటః కాంస్యవాద్య భరత నాట్యాలంకార కిన్నర కింపురుష రుద్రవీణ ముఖవీణ। వాయువీణా తుంబురవీణ గాంధర్వవీణ నారదవీణ సర్వమండల రావణ హస్తవీణా హస్తక్రియాలంక్రియాలంకృతానేక విధవాద్యా పాపీకూప తటాకాది గంగా యమునా రేవా వరుణ శోణ నది శోభ నది సువర్ణముఖే వేగవతి వేత్రవతి క్షీర నది బాహు నది గరుడ నది కావేరీ తామ్రపర్ణే ప్రముఖాః మహాపుణ్యనద్యః సదన తీర్థైః సహోభయ కూలంగత సదా ప్రవాహ ఋగ్యజుస్సామధర్వణ వేద శాస్త్రేతిహాస పురాణ సకల విద్యాఘోష భానుకోటి ప్రకాశ చంద్రకోటి సమాన నిత్య కళ్యాణ పరంపరోత్తరాభివృద్ధిర్భూయాదితి భవంతో మహాంతోనుగృహంతు. బ్రహ్మణ్యో రాజా ధార్మికోస్తు, దేశోయం నిరభద్రవోస్తు, సర్వే సాధు జనా సుఖినో విలసంతు, సమస్త సన్మంగళాని సంతు, ఉత్తరోత్తరాభివృద్ధిరస్తు, సకల కళ్యాణ సమృద్ధిరస్తు. శ్రీరంగ సూరినేదం శ్రీశైలానంత సూరి వంశ్యేన భక్త్యా రచితం హృద్యం గద్యం గృహ్ణాతు వెంకటేశానః. వృషశైలాధిప ఏవ దైవతన్నః, వృషభాద్రీశ్వర ఏవ దైవతన్నః, ఫణిశైలాధిప ఏవ దైవతన్నః, భగవాన్ వెంకట ఏవ దైవతన్నః, శ్రీ శ్రీనివాస కులదైవతన్నః, శ్రీ శ్రీనివాస పరదైవతన్నః, శ్రీ శ్రీనివాస పరమం ధనన్నః, శ్రీ శ్రీనివాస పరమాగతిర్నః. త్వత్రాజ్యే భాగ్యలక్ష్మీః కరతలకమలే సర్వదా ధాన్యలక్ష్మీః, దోర్దండే వీర్యలక్ష్మీః, హృదయ సరసిజే భూతకారుణ్యలక్ష్మీః, ఖడ్గాగ్రే శౌర్యలక్ష్మీః, నిఖిల గుణగణాడంపరే కీర్తిలక్ష్మీః, సర్వాంగే సౌమ్యలక్ష్మీః, మయుతు విజయతాం సర్వ సామ్రాజ్యలక్ష్మీః. శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం, శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం. శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం, సేతుతీర్థ నివాసాయ శ్రీనివాసాయ మంగళం. మంగళాశాసన పరైర్మదాచార్య పురోగమైః సర్వైశ్చ పూర్వైరాచార్యైః సత్కృతాయాస్తు మంగళం. ఏడుకొండలవాడ వెంకటరమణ గోవింద, సేతుతీర్థ నివాస శ్రీనివాస గోవింద. Dear devotees, we are going to conclude this evening live telecast right now. We will get back to you tomorrow evening 6:30. Pradosham Shri Shiva Abhishekam. So all of you keep watching and seek blessings from Shri Venkateshwara Swami, Shri Shankara Narayana Swami. Thank you and God bless you.